ब्रह्मोऽहं सूरयः तेजोवारिहृदां यथा विनिमयो यत्तत् सर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। इदानीं कः श्लोकः भवति? 18 श्लोकः। एवं च तस्मिन् नरदेवदेवे। हम्म, हम्म, कुत्र वर्तते भोः? तदभूत् पुनश्च भूयात् विहाय इति स्म राजा व्यवसाययुक्तप्राचीनकाग्रेषु गृहेषु धीरः उदन्मुखो दक्षिणकूल आस्ते समुद्रपत्न्याः सुसुते न्यस्तभारः विहाय सर्वं नरदेवचिह्नं केयूरहाराङ्गदमौलिरत्नान् रत्नाङ्गुलीयान् विमलान् निरस्य पवित्रपाणिः मुनिवेश आस्ते। इदानीं कथं वर्तते परीक्षते? भागवतस्य श्रवणकाले तस्य वेशभूषादिकं कथं वर्तते इति उच्यते अत्र। विहाय आचार्य कः श्लोकः अत्र? विहाय सर्वं नरदेवचिह्नं केयूरहाराङ्गदमौलिरत्नान्। पद्मावती अस्माकं वर्तते एवं नैव भोः 28 नास्ति, क्षम्यताम्। 28 कुतः आचार्य? दूरमेतत्। नैव भोः, एतत् सर्वं समाप्तं किल भोः? 27 समाप्तं। 27 अनन्तरं किम् आगच्छति? 28 किल आचार्य पद्मावती? न 18 श्लोकः। 18 न तत्र पूर्वपाठ्ये इति स्मराजाद्यवसाययुक्ता एवं तत्र न्यस्तभारः पर्यन्तं श्लोकः तदभूत् किल? तदभूत्। आम्, अनन्तरं न्यस्तभारः। कः श्लोकः? अनन्तरम् अस्माकं ग्रन्थे अस्माकं पाठ्ये एवं च तस्मिन् नरदेवदेवे प्रयोपविष्टे दिवि देवसङ्घाः। एकः श्लोकः अत्र अधिको वर्तते। आहा। विहाय नरदेवचिह्नं केयूरहाराङ्गदमौलिरत्नान् रत्नाङ्गुलीयान् विमलान् निरस्य पवित्रपाणिर्मुनिवेदास्ते। तदनन्तरं एवं च तस्मिन् नरदेवदेवे प्रायोपविष्टे दिवि देवसङ्घाः प्रशस्य भूमौ व्यकिरन् प्रसूनैः मुदा मुहुर्दुन्दुभयश्च नेदुः। इदानीम् अयं राजा भूमौ प्रायोपविष्टः इति अत्र वर्तते। एवं च तस्मिन् नरदेवदेवे प्रायोपविष्टे सति भूमौ सः नरदेवदेवः, नरदेवानां देवः कः? राज्ञां देवः, राजाधिराजः कः? परीक्षते। अर्थात् सः सम्राट् वर्तते। सः सम्राट् किं कृतवान्? प्रायोपविष्टे सति भूमौ प्रायोपविष्टे सति पूर्णरूपेण उपवासव्रतं स्वीकृत्य ऋषिभिः हरिघातां श्रोतुं यदा सन्नद्धः संवृत्तः तस्मिन् काले दिवि देवलोके देवसङ्घाः किं कृतवन्तः? दिवि इत्यस्य स्वर्गलोके इति न, अन्तरिक्षलोकं प्रति आगत्य अन्तरिक्षलोके देवसङ्घाः देवतानां समूहाः प्रशस्य एवं प्रशस्य अनेन यत् कर्म स्वीकृतम् इदानीम् अवसानकाले तत् कर्म सम्यक् प्रशस्य मुदा अत्यन्तं सन्तोषेण प्रसूनैः मुदा व्यकिरन् प्रसूनैः प्रशस्य मुदा अत्यन्तं सन्तोषेण व्यकिरन् अर्थात् वर्षितवन्तः। अनन्तरं मुहुः पुनः पुनः भूयो भूयः वारं वारं दुन्दुभयश्च नेदुः। आकाशप्रदेशे दुन्दुभयश्च नेदुः। ननाद नेदतुः नेदुः। नदी नद अव्यक्ते शब्दे नदति ननाद लिट्लकारः ननाद नेदतुः नेदुः। अतः नेदुः दुन्दुभयः नेदुः बहुवचनम्। अतः दुन्दुभयः नेदुः कुत्र?
आकाशप्रदेशे अथवा भूप्रदेशेपि दुन्दुभयः नेदुः इति उक्तम्। अनन्तरम् एवञ्च तस्मिन्नरदेवदेवे प्रायोपविष्टे दिवि देवसङ्घाः प्रशस्य भूमौ व्यकिरन् प्रसूनैः मुदा मुहुर्दुन्दुभयश्च नेदुः इति उक्तम्। अनन्तरं महर्षयो वै समुपागता ये प्रशस्य साध्वित्यनुमोदमानाः ऊचुः प्रजानुग्रहशीलसाराः यदुत्तमश्लोकगुणानुरूपम्। अनन्तरं सः एवञ्च अत्र यत् उत्तमश्लोकस्य यदुत्तमश्लोकगुणानुरूपं यदुत्तमश्लोकः उत्तमश्लोकः इत्यस्य अर्थः कः? उत्तमः श्लोकः यस्य सः उत्तमश्लोकः। श्लोकः इत्यस्य कीर्तिः इत्यर्थः, ज्ञातं वा? अतः उत्तमश्लोकः इत्यस्य उत्तमकीर्तिः कः? हरिः। यदुत्तमश्लोक यस्य उत्तमश्लोकः श्लोकः कः? यः हरिः। तद्विषयकाः गुणाः हरिविषयकाः गुणाः के गुणाः? ज्ञानभक्त्यादयः गुणाः येषान्ते यदुत्तमश्लोकगुणाः तेषाम् अनुरूपम् अनुकूलं वाक्यं तत्। अनुकूलं वाक्यं गुणानुरूपं वाक्यं तत्। अनन्तरं पुष्पवृष्ट्यादिकं दृष्ट्वा आकाशप्रदेशात् पुष्पवृष्टिः समागता। तद्दृष्ट्वा भूमौ समुपागताः महर्षयः एतत् सर्वम् आश्चर्यकरं दृष्ट्वा ते साधु साधु अनुमोदमानाः राजानं प्रशस्य साधु साधु समीचीनं समीचीनं त्वया प्रायोपवेशः स्वीकृतः। अनन्तरं हरिगाथां श्रोतुं भवान् प्रवृत्तः। तद् अनुसृत्य देवाः दुन्दुभयः देवतानां दुन्दुभयः नेदुः। अनन्तरं देवाः पुष्पवृष्टिं चक्रुः। एतत् सर्वं साधु समीचीनं वर्तते इति अनुमोदमानाः अत्यन्तं सन्तोषेण अनुमोदमानाः अर्थात् तस्य अनुमोदनं चक्रुः। अनुमोदमानाः महर्षयः ऊचुः। किम् ऊचुः? वाक्यम् ऊचुः इत्यर्थः। कथं भूताः ते? कथं भूताः ते? प्रजानां साधुजनानाम् अनुग्रहे शीलसारौ स्वभावसामर्थ्ये येषान्ते तादृशाः प्रजानुग्रहशीलसाराः के? महर्षयः। कीदृशाः महर्षयः? प्रजानुग्रहशीलसाराः। प्रजानाम् अनुग्रहः अनुग्रहे शीलश्च सारश्च शीलसारो। प्रजानाम् अनुग्रहः प्रजानुग्रहः प्रजानुग्रहे शीलसारो येषान्ते प्रजानुग्रहशीलसाराः। शीलः इत्यस्य स्वभावः इत्यर्थः। सारः इत्यस्य सामर्थ्यम् इत्यर्थः। एवञ्च तेषां स्वभावोऽपि एवं वर्तते। प्रजानाम् अनुग्रहे अनन्तरं सामर्थ्यमपि वर्तते। अतः प्रजानुग्रहे शीलश्चासौ सारश्च शीलश्च सारश्च शीलसारौ। प्रजानुग्रहे शीलसारौ प्रजानुग्रहशीलसारौ। एवञ्च प्रजानुग्रहशीलसाराः के? शीलश्च सारश्च शीलसारौ। प्रजानुग्रहे शीलसारौ येषान्ते प्रजानुग्रहशीलसाराः के? महर्षयः। ते अत्र समुपागताः राज्ञा यदाचरितं तत्सर्वं दृष्ट्वा श्रुत्वा अनन्तरं देवतानां चरितं देवतानां चेष्टां च दृष्ट्वा अनन्तरं दुन्दुबीनां नादञ्च श्रुत्वा साधु साधु इति अनुमोदमानाः वाक्यं यद् ऊचुः
इत्यर्थः अत्र वाक्यम् इति नास्ति तेषाम् अनुरूपम् अनुकूलं वाक्यम् ऊचुः इति अस्माभिः वाक्यम् इति अत्र स्वीकरणीयं भवति महर्षयो वै समुपागता ये प्रशस्य साद्वित्य नमोदमाना ऊच प्रजानुग्रहशीलसारा यदुत्तमश्लोकगुणानुरूपं किं वाक्यम् इत्यर्थः गुणानुरूपं वाक्यम् अर्थात् हरिविषयक अनुकूलवाक्यं ते हरिविषयकाः गुणाः गुणाः तदनुकूलं वाक्यं ते ऊचुः आकांक्षा कथं भवति आचार्य प्रश्नं वा पृच्छामि अनुमोदमानाः इति शनच् प्रत्यय वा शानच् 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 अनुमोदते इति अनुमोदमानः अनुमोदन्ते इति अनुमोदमानाः शानच् प्रत्ययन्तः शब्दः ओके आत्मनेपदौ शानच् भवति परस्मैपदौ पुनः शत्रुप्रत्ययः भवति यदि धातुः गच्छन् गच्छन्तः इति भवति तर्हि वन्दते वन्देते वन्दन्ते इति वर्तते अतः सः देवदत्तः वन्दमानः सन् हरिं वन्दमानः सन् काननं जगाम इति तथा वन्दमानः सन् इति आत्मनेपदौ अतः अनुमोदते इति अनुमोदमानाः ऊचुः के ऊचुः महर्षयः ऊचुः कीदृशाः महर्षयः समुपागताः महर्षयः समुपागताः पुनः कीदृशाः प्रजानुग्रहशीलसाराः किम् ऊचुः यदुत्तमश्लोकगुणानुरूपं वाक्यम् ऊचुः किं कृत्वा प्रशस्य किमिति प्रशस्य साधु इति प्रशस्य के अनुमोदमानाः इति एवञ्च कीदृशाः अनुमोदमानाः एवञ्च साधु इति अनुमोदमानाः तत्र समागताः ये महर्षयः राजानं प्रशस्य अनन्तरं ते कीदृशाः प्रजानुग्रहशीलसाराश्च ते यदुत्तमश्लोकगुणानुरूपं वाक्यम् ऊचुः इत्यन्वयः उवाच ऊचतुः ऊचुः बृहन्व्यक्तायां वाचि लिट् लकारः बहुवचने ऊचुः इति रूपं यदुत्तमश्लोकः हरिः इत्यर्थः न वा इदं राजर्षिवर्य चित्रं भवत्सु कृष्णं समनव्रतेषु ये अध्यासनं राजकिरीटजुष्टं सद्यो जहुर्भगवत्पार्श्वकामाः एतद्वर्तते वा न वा इदं राजर्षिवर्यं चित्रं भवत्सु कृष्णं समनव्रतेषु ये अध्यासनं राजकिरीटजुष्टं सद्यो जहुः भगवत्पार्श्वकामाः समीचीनं वर्तते अध्यासनं नाम किं सिंहासनम् इत्यर्थः राज्ञां मण्डलपतीनां किरीटैः जुष्टम् अर्थात् सेवितम् इत्यर्थः राज्ञां किरीटैः जुष्टं सेवितं सिंहासनं पराहित्य कालक्षेपः न कृतः अतः कालक्षेप राहित्यद्योतनार्थः सद्यशब्दः सद्य एव अर्थात् कालक्षेपं न कृतवन्तः इत्यर्थः न वा इदं राजर्षिवर्यं चित्रं भवत्सु कृष्णं समनव्रतेषु इति उच्यते तदेव वाक्यं दर्शयति न वा इति किं वाक्यम् उक्तं तैः महर्षिभिः इति चेत् इदं राज्यं परित्यज्य प्रायोपवेशनं भवत्सु पाण्डववंश उत्पन्नेषु ये पाण्डवाः सद्यः कालविलम्बम् अकृत्वा अध्यासनं सिंहासनं जहुः इत्यर्थः न वा इदं राजर्षिवर्य संबोधनं किमिति संबोधनं
हे राजर्षिवर्य भवत्सु कृष्णं समनुव्रतेषु भवत्सु भवन्तः सर्वे कीदृशाः राजानं प्रति एवम् उक्तवन्तः परीक्षित राजानं प्रति किम् उक्तवन्तः हे राजन् हे राजर्षिवर्य भवन्तः पाण्डवाः किं कृतवन्तः पाण्डवाः सर्वे कृष्णं समनुव्रतेषु भवत्सु सर्वदा श्रीकृष्णमेव भवन्तः अनुसृताः अनुव्रतेषु भवत्सु ये अध्यासनं राजकिरीटदुष्टं राज्ञां किरीटैः जुष्टं सेवितम् अर्थात् बहवः राजानः भवतां समीपमागत्य सकिरीटाः ते राजानः नमस्कारं चक्रुः तादृश सार्वभौम पदवीम् आरूढाः भवन्तः अतः राजकिरीटजुष्टं भवताम् अध्यासनं भवतां सिंहासनं तादृश सिंहासनं सद्यः तत्क्षणमेव यदा वैराग्यमागतं तत्क्षणमेव भगवत्पार्श्वकामाः भगवतः श्रीकृष्णस्य पार्श्वकामाः पार्श्वं समीपं कामयमानाः ते पाण्डवाः सद्यः एव ये अध्यासनं जहुः अर्थात् सिंहासनं त्यक्तवन्तः तादृश वैराग्यशालिनः पाण्डवाः अतः भवानपि पाण्डवेयः वर्तते पाण्डवकुलोत्पन्नो वर्तते अतः भवानपि किं कृतवान् यदा तक्षकात् मम मरणं भवति इति श्रुत्वा तत्क्षणमेव स्वसुते राज्यभारं न्यस्य वैराग्यं स्वीकृत्य वेशभूषादिकं सर्वं परित्यज्य ऋषिवेषं धृत्वा ब्राह्मणान् ऋषीन् महर्षीन् आहूय हरिगातां श्रोतुं सद्य एव प्रवृत्तवान् एतत् भवतां वंशानुकूलो वर्तते भवतां वंश पाण्डववंशसमुत्पन्नस्य भवतः इदमत्यन्तम् उचितं वर्तते इति श्लाघितवन्तः त्रिविक्रमः ज्ञातं वा न वा इदं राजर्षिवर्य आमां सुन्दरं चित्रं भवत्सु कृष्णं समनुवृतेषु इदं न अस्माकं न चित्रम् इति उच्यते महर्षिभिः राजन् यदा तक्षकात् मरणं जायते इति भवान् श्रुतवान् किल तत्क्षणमेव सिंहासनं त्यक्तवान् एतद् दृष्ट्वा अस्माकम् अत्यन्तम् आश्चर्यं नैव सञ्जायते कुतः न सञ्जायते पाण्डवानां रीतिः एव एवं वर्तते पाण्डवानां शैली एवं वर्तते पाण्डवानां व्यवहारः आचारः एवमेव वर्तते इति उच्यते अतः पाण्डवकुलोत्पन्नः भवानपि एवमेव करोति अतः अत्र चित्रं किम् आश्चर्यं किम् यदि न कृतं स्यात् भवता तर्हि एव अस्माकम् आश्चर्यं भवति किमयं पाण्डवकुलसमुत्पन्नो वर्तते परन्तु सिंहासनं तक्षकात् मरणभीतिं सम्प्राप्यापि सिंहासनं न त्यजति भोः अत्यन्तम् आश्चर्यम् इति कथयेयुः परन्तु अयम् अध्यासनं त्यक्तवान् सिंहासनं त्यक्तवान् अतः ऋषयः किमूचुः ऋषयः तदेव उच्यते न वा इदं हे राजर्षिवर्य कृष्णं समनुवृतेषु भवत्सु इदम् अस्माकं कृते न चित्रं न आश्चर्यं नैव आश्चर्यम् अस्माकं कृते कुतः नाश्चर्यं पाण्डववंशे समुत्पन्नः तदेव उच्यते राजकिरीटजुष्टम् अध्यासनम् अत्यन्तं महत्त्वपूर्णं सर्वैः पूज्यतमम् इदं सिंहासनं ये भगवत्पार्श्वकामाः श्रीकृष्णस्य पार्श्वम् अर्थात् मोक्षकामाः इत्यर्थः श्रीकृष्णस्य पार्श्वम् इत्यस्य श्रीकृष्णस्य सामीप्यकामाः इत्यस्य मोक्षकामाः अतः यदा वैराग्यं सम्प्राप्तं तत्क्षणमेव तेऽपि अध्यासनं
राजकिरीटजुष्टम् अध्यासनं सद्यः एव कालक्षेपं न कृत्वा ते अध्यासनं जहुः इति वाक्यम् उक्तवन्तः इदानीम्। अनन्तरं सर्वे वयं तावदिहास्महे अथ कलेवरं यावदसौ विहाय अजं परं विरजस्कं विशोकं यास्यत्ययं भागवतप्रधानः। अयं श्लोकः वर्तते वा? सर्वे वयं इहास्महे अथ कलेवरं यावदसौ विहाय अजं परं विरजस्कं विशोकं यास्यत्ययं भागवतप्रधानः। असौ अयं विशोकं विशोकं नित्यनिर्धुक्कं कुतः विरजस्कम् अशोभने शोभनाध्यासबुद्धिरहितं विरजस्कं रजस्कम् इत्यस्य अशोभनेषु पदार्थेषु शोभनज्ञानं रजस्कं भवति। विरजस्कं नाम अशोभनेषु पदार्थेषु शोभन अध्यासबुद्धिः यस्य नास्ति सः विरजस्कः इति उच्यते। अर्थात् रजोगुणयुक्तः न इत्येव अर्थः। विरजस्कः कुतः कुतः परं त्रिगुणातीतं परं पूर्णं वा कुतः अजं जन्मजरा मरणादिरहितं हरिं यास्यति इत्यर्थः। तत्र अन्वयः। सर्वे वयं तावदिह अस्महे अथ कलेवरं यावदसौ विहाय अजं परं विरजस्कं विशोकं यास्यत्ययं भागवतप्रधानः। एवम् उक्तवन्तः। अयं भागवतप्रधानः वर्तते। सः कुत्र गच्छति? अजं न जायते इति अजः तम् अजम् अर्थात् परं सर्वोत्तमं विरजस्कं विरजस्कं नाम शोभनाध्यासबुद्धिरहितं परं त्रिगुणातीतं परम उत्कृष्टं सर्वोत्तमं पूर्णं वा अजं जन्ममरणादिरहितं हरिं यास्यति। कः? अयं भागवतप्रधानः अवश्यं हरिं यास्यति। विशोकं शोकादि दुःखादि दोषरहितम् अर्थात् सकलदोषविवर्जितं सकलगुणपरिपूर्णं त्रिगुणातीतं नित्यं हरिं अयं भागवतप्रधानः अवश्यं यास्यति इति महर्षयः ऊचुः। त्रिविक्रमः हरये नमः। मां पश्यतो मां पदे शिरसा ताडयति भवान् इति। सर्वे वयं तावदिह इह आस्महे अथ कलेवरं यावदसौ विहाय अयम् असौ यावत् कलेवरं विहाय यावत् असौ कलेवरं विहाय यावत्पर्यन्तम् असौ राजा स्वकलेवरं विहाय स्वशरीरं त्यक्त्वा हरिसमीपं यावत्पर्यन्तं गच्छति तावत्पर्यन्तं वयं सर्वे तावत् इह आस्महे अत्रैव वयं भवामः इति ते उक्तवन्तः। हे राजन्, चिन्तां मा करोतु। यावत्पर्यन्तं भवान् स्वशरीरं त्यक्त्वा तक्षकात् वा अन्यद्वा मरणं प्राप्य स्वकलेवरं त्यक्त्वा यावत्पर्यन्तं भवान् न गच्छति तावत्पर्यन्तं वयम् अत्रैव भवामः। चिन्तां न करोतु। सर्वे वयं तावदिह आस्महे इति उक्तं भागवतप्रधान। कुतः इत्यतः आहुः यतोऽयं भागवतप्रधानः। कुतः न गच्छन्ति इति चेत् अयं भागवतप्रधानो वर्तते परीक्षिते।
अतः भागवतप्रधानं परित्यज्य कथं वा अन्यत्र वयं गच्छामः इति ऋषयः। अतः एतदुक्तं भागवतप्रधानः इति अयं शब्दः अत्र उल्लिखितः। सर्वे वयं तावदिहास्महे अथ कलेवरं यावदसौ विहाय अजं परं विरजस्कं विशोकं यस्यत्ययं भागवतप्रधानः इत्युक्तम्। आश्रुत्य तदृशिगणवशः परीक्षिन् समं मधुश्च्युत गुरुशापव्यलीकम् आभाषत येनान् अभिवन्द्य युक्तः शुश्रूषमाणः चरितानि विष्णोः। हरे नमः।